श्री देवसेन अष्टोत्तरशतनामावली। ॐ श्री पीताम्बर्यै नमः। ॐ श्री देवसेनायै नमः। ॐ दिव्यायै नमः। ॐ श्री उत्पलधारिण्यै नमः। ॐ श्री अणिमायै नमः। ॐ श्री महादेव्यै नमः। ॐ श्री कलालिन्यै नमः। ॐ श्री ज्वालानेत्रे नमः। ॐ श्री महालक्ष्म्यै नमः। ॐ श्री वाराह्यै नमः। ॐ श्री ब्रह्मविद्यायै नमः। ॐ सरस्वत्यै नमः। ॐ श्री उषायै नमः। ॐ श्री प्रकृत्यै नमः। ॐ श्री शिवायै नमः। ॐ श्री सर्वाभरणभूषितायै नमः। ॐ श्री शुभरूपाय नमः। ॐ श्री शुभकर्यै नमः। ॐ श्री प्रत्यूषायै नमः। ॐ श्री महेश्वर्यै नमः। ॐ श्री अचिन्त्यै नमः। ॐ श्री अकोभ्यायै नमः। ॐ श्री चन्द्रवर्णायै नमः। ॐ श्री कलाधरायै नमः। ॐ श्री पूर्णचन्द्रायै नमः। ॐ श्री सर्वायै नमः। ॐ श्री रक्षायै नमः। ॐ श्री इष्टसिद्धिप्रदायकायै नमः। ॐ श्री मयाधरायै नमः। ॐ श्री महामायिन्यै नमः। ॐ श्री प्रवालवदन्यायै नमः। ॐ श्री अनन्तायै नमः। ॐ श्री इन्द्राण्यै नमः। ॐ श्री इन्द्ररूपिण्यै नमः। ॐ श्री इन्द्रशक्त्यै नमः। ॐ श्री परायण्यै नमः। ॐ श्री लोकाध्यक्षायै नमः। ॐ श्री सुराध्यक्षायै नमः। ॐ श्री धर्माध्यक्षायै नमः। ॐ श्री सुन्दर्यै नमः। ॐ श्री सुधाग्रतायै नमः। ॐ श्री सुस्वरूपायै नमः। ॐ श्री स्कन्दभार्यायै नमः। ॐ श्री सत्प्रभायै नमः। ॐ श्री ऐश्वर्यासनायै नमः। ॐ श्री अनन्द्यायै नमः। ॐ श्री कावेर्यै नमः। ॐ श्री तुङ्गभद्रायै नमः। ॐ श्री ईशानायै नमः। ॐ श्री लोकमात्रे नमः। ॐ श्री ओजसे नमः। ॐ श्री तेजसे नमः। ॐ श्री अपावहायै नमः। ॐ श्री सद्योजातायै नमः। ॐ श्री स्वरूपायै नमः। ॐ श्री भोगिन्यै नमः। ॐ श्री पापनाशिन्यै नमः। ॐ श्री सुखासनायै नमः। ॐ श्री शुभाकारायै नमः। ॐ श्री महाचत्रायै नमः। ॐ श्री पुरातन्यै नमः। ॐ श्री वेदायै नमः। ॐ श्री वेदरसाय नमः। ॐ श्री वेदगर्भाय नमः। ॐ श्री त्रयीमये नमः। ॐ श्री साम्राज्यायै नमः। ॐ श्री सुधाकारायै नमः। ॐ श्री काञ्चनायै नमः। ॐ श्री हेमभूषणायै नमः। ॐ श्री मूलाधिपायै नमः। ॐ श्री पराशक्त्यै नमः। ॐ श्री पुष्करायै नमः। ॐ श्री सर्वतोमुख्यै नमः। ॐ श्री देवसेनायै नमः। ॐ श्री उमायै नमः। ॐ श्री पार्वत्यै नमः। ॐ श्री विशालाक्ष्यै नमः। ॐ श्री हेमवत्यै नमः। ॐ श्री सनातनायै नमः। ॐ श्री बहुपर्णायै नमः। ॐ श्री गोपवत्यै नमः। ॐ श्री सर्वस्यायै नमः। ॐ श्री मङ्गलकारिण्यै नमः। ॐ श्री अम्बायै नमः। ॐ श्री गणाम्बायै नमः। ॐ श्री विश्वाम्बायै नमः। ॐ श्री सुन्दर्यै नमः। ॐ श्री त्रिपुरसुन्दर्यै नमः। ॐ श्री मनोन्मन्यै नमः। ॐ श्री चामुण्डायै नमः। ॐ श्री नायिकायै नमः। ॐ श्री नागधारिण्यै नमः। ॐ श्री स्वधायै नमः। ॐ श्री विश्वतोमुख्यै नमः। ॐ श्री सुराध्यक्षाय नमः। ॐ श्री सुरेश्वर्यै नमः। ॐ श्री गुणत्रयाय नमः। ॐ श्री दयारूपिण्यै नमः। ॐ श्री अभियागतिगायै नमः। ॐ श्री प्राणशक्त्यै नमः। ॐ श्री परादेव्यै नमः। ॐ श्री शरणागतरक्षकाय नमः। ॐ श्री अशेषहृदयाय नमः। ॐ श्री देव्यै नमः। ॐ श्री सर्वेश्वर्यै नमः। ॐ श्री वेदसाराय नमः। ॐ श्री सिद्धिदायै नमः। ॐ श्री देवसेनायै नमः। इति श्री देवसेनाष्टोत्तरशतनामावली सम्पूर्णम्।